श्री गुरुभ्यो नमः। हरिः ओम्। समेषां संस्कृत भाषा प्रेमिणाम् अयम् अपूर्वः अवकाशः अस्ति। सः विषयः इदानीं मया उच्यते। स एव राघवेन्द्र गुरूणां जपालय ट्रस्ट द्वारा एकं नूतनम् अभियानम् इदानीं प्रचलिष्यति। अस्य अभियानस्य मुख्यम् उद्देश्यमस्ति ओम श्री राघवेन्द्राय नमः इति अस्य मन्त्रस्य जपकरणम्। कुत्र स्थित्वा जपः कर्तव्यः? गृहे एव स्थित्वा जपः। केवलं 10 निमेषमारभ्य 15 निमेषपर्यन्तमात्रं जपः। कियत्पर्यन्तं कदा अस्य आरम्भः इत्युक्तौ जुलै 12 अस्य आरम्भः, आगस्ट् 30 मध्याराधन सन्दर्भः आहत्य अत्र 48 दिनानि यावत् अर्थात् 48 डेस् पर्यन्तम् अयं जपकार्यक्रमः अस्ति। इदमग्रे अहं वदामि, भवताम् आश्चर्यं भवति। 108 नाम 800 पर्यन्तं कोटि संख्याक मंत्र जपः कर्तव्यः इति एतैः संकल्पितः वर्तते। अयं महान् विषयः अस्ति। एकं वचनमस्ति, राघवेन्द्र गुरूणाम् अत्यन्तं प्रियपात्रः अपणाचार्यः वदति ओम श्री राघवेन्द्राय नमः इत्यष्टाक्षर मन्त्रतः जपितात् भावितान् नित्यम् इष्टार्थाः स्युः न संशयः इति। भवतां सर्वेषाम् अस्य वचनस्य अर्थः स्पष्ट एव, मया न वक्तव्यः अस्ति। किञ्च 48 दिनपर्यन्तम् अस्माभिः कर्तुं शक्यते वा इति न चिन्तयन्तु। प्रारम्भमात्रं यदि भवद्भिः क्रियते चेत् अवश्यम् इदं सफलं भवति। गुरूणां कृपा सर्वेषाम् अवश्यं भवति। गृहे स्थित्वा अस्य अभियानस्य सर्वेपि साहाय्यं कुर्वन्तु, सर्वेपि अत्र सहचरिताः भवन्तु इति प्रार्थयित्वा समेषां भवदीयानां भवतांश्च तत्र राघवेन्द्र गुरूणाम् अनुग्रहं सम्प्रार्थ्य मया विरम्यते। श्रीमध्वेशार्पणमस्तु। अपरः विषयः, अत्र वाट्सएप नंबर प्रेषितमस्ति, अत्र द्रष्टुं शक्यते। तद्वारा भवद्भिः तत्र एकं मेसेज प्रेषणीयं भवति। तदानीं भवतां कृते लिंक द्वयं तत्र प्रेष्यते। तत्र गूगल फॉर्म लभ्यते। गूगल फॉर्म मध्ये भवतां नाम, भवदीयानां च सम्बन्धिकानां नाम, पुनः तत्र ग्रामस्य नाम, एतत् सर्वं स्थापनीयम्। अग्रे भवतः नाम तत्र स्थाप्यते, भवतां योगदानम् अग्रे भवति। तत्सर्वं मनसि निधाय कुर्वन्तु। अवश्यं गूगल फॉर्म तत्र पूरयन्तु इति अत्र सम्प्रार्थ्यते। ओम श्री राघवेन्द्राय नमः।